चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः। पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रे ते तन्त्रम् क्षितितलमवातीतरदिदम्। शिवशक्तिः कामः क्षितिरतरविः शीतकिरणः स्मरोऽहं सह शक्रः तदनु च परामारहरयः। अमिहृल्लेखाभिः तिसृभिरवसासेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम्।